गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञं हवं देवी जुजुषाना घृताची शक्मान्नो वाचमुशते शृणोतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः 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 शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्तिः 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 शान्तिः। ॐ नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परादुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुत्यासगुं शिवामतस्तां जुष्टा देवेभ्यः शर्ममेत्यौ शर्म पृथिवी शर्म विश्वमिदं जगतु शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरन उपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयाशं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुत्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु मदन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ शन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् शमुषा नो व्युच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुमृडैका सरस्वती माते व्योमसन्दृशि इडायै वास्त्व शिवास्तु मत्वास्तु मन्तो भूयास्म मा वास्तोऽस्थित्स्मह्यवास्तु स भूयाद्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म मा प्रतिष्ठायाश्चित्स्मह्यप्रतिष्ठः स भूयाद्योऽस्मान् द्वेष्टि यञ्च वयं द्विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजो देवानां दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यदतो वातते गृहे मृतस्य निधुरुहितः ततो नो देहि जीवसे ततो नो धेहि भेषजं ततो नो मह आवह वात आवातु भेषजं शम्भूर्मयो भूर्नो हृदे प्रण आयोगुं शितारिषतु इन्द्रस्य गृहोऽसितं त्वा प्रपद्ये सगुस्साश्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूर्भुवः शुभः प्रपद्ये वायुं प्रपद्येनार्तां देवतां प्रपद्ये श्मानमाखनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षं उर्वन्तरं बृहदग्नयः पर्वताश्च ययावातस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानशानि
प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभीषु नः सखीनामविता चरित्रूणां शतं भवस्योतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेधा अर्षयो नाधमानाः अपध्वान्तमूर्नुहि पूर्धिचक्षुर्मुग्ध्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिश्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चरुशनीनाम् अपोयाचामि भेषजं सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियञ्च वयं द्विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे तधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजगते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्वथा आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुं समयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं समयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचगुं समयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्ति आदित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्व शान्तिः पुरुषशान्तिः ब्रह्मशान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तया हगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च हरीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्त मामागुश्रीश्च हरीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य सुष्मेनोदस्था ममृतागुम् अनु तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्छरतु पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीतास्याम शरदः शतं ज्योक्ष सूर्यं दृशे य उदगान् महतोर्णवाद्विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीकुं सदेवां यदहं वेद तदहं धारयामि मामद्वेदोऽधिविश्रसतु मेधामनीषेमा विशतागुं समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयानि सर्वमायुरयानि आभिर्गीर्भिर्यदतो न ऊनमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अथ ते श्याम ब्रह्म प्रवाति स्म तन्नो माहासीतु ओम शांति शांति शांतिः ओम सन्त्वा सिञ्चामि यजुषा प्रजामायुर्धनञ्च ओम शांति शांति शांतिः ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि
त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 ॐ तच्छंयोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ॐ नमः शिवाय।